श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाम् ब्रह्मणस्पतः न शृण्वन्नोतिभिः सेदसाधनम्। प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। प्रातरग्निं भ्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणः प्रातरश्विनः प्रातर्जितं भूषणं ब्रह्मणस्पतिं प्रातः सोमोदरुद्रगुं हुवेम प्रातर्जितभगमुग्रगुं हुवेम वयं पुत्रमतिथेर्यो विदर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरच्युत राजाचिद्ध्यं भगं वक्षेभ्य भगप्रणेधर्भगः सत्यराजः भगेमान् धियमुत वदतन्नः भगप्रणो जनयगो विरश्वैः भगप्ररभर्हबन्तस्यामः उदेदानीं भगवन्तस्यामः उद प्रविद्धौदमध्येन्ना उदोदिता भगवन् सूर्यश्च वयं देवानागुं सुमतौ श्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तस्यामः तं त्वा भगः सर्वहिज्यो हवीमि क्षणो भगपुर एताववेह समद्भरा योषसो नमन्थ दधिग्रावे वशुचये पथाय अर्वाचेर्नं वसुविधं वहन्नः रसमिवाश्वाभाजिनः वहन्तुरश्वावतेर्गौमतेर्न उषाशः वीरमतेर्सदमुच्चन्तु भद्राः धृतं दुहानागुं विश्वधप्रवीणाः योऽयं पादस्वस्तिभिः सदा नः सोमाग्नेर्भागिरघुं सन्तमथा भागुं सुगीर्षति अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु ओपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आभो वाग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपदायतनं वेद आयतनवान् भवति आपो वा मुष्यतपदायतनम् आयतनवान् भवति
एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद आयतनं वेद आयतनवान् भवति अर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्स्वनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसय्यसाहिने नमो वयं दैः श्रवणाय गुर्महे तमे कामान् कामकामाय मह्यम् कामेश्वरो वैः श्रवणो दधातु कुबेराय वैश्रवणाय महाराजाय नमः कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः हरेण नाकं निहितं गुहायां विभ्राजते तथ्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् संन्यासयोगाध्यतयः शुद्धसत्त्वाः हे ब्रह्मलोके कुमरान्तकाले परामृतात् परिमुच्यन्ते सर्वे नखरं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसव्यस्तम् तत्रापि दग्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते स प्रतिष्ठितः तस्य प्रकृतिरेधस्य यः परस्य महेश्वरः ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् शरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं
नारायण जय विठ्ठला बोलो रघुपति राघव राजा राम पतित पावन
समस्तलोका
सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शान्ति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की।